गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारम् श्रीनिवासमहं भजे। अथ संकल्पः श्रीमदादिवराहक्षेत्रे विराजमानस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीपद्मावती जानेः भगवतः श्रीवेङ्कटेश्वरस्वामिनः सन्निधौ धर्मविग्रहस्य श्रीरामचन्द्रप्रभोः पादसेवकस्य हनुमतः प्रसादेन अस्मिन् भुवने अतिशीघ्रमेव समस्त दुष्प्रभावकारक विशोचिकाग्निमेः विनाशनार्थं सर्वरोगोपशान्त्यर्थं सर्वेषाम् आस्तिकमहाजनानां सर्वविधसुस्थिरतासिद्ध्यर्थं विद्यावित्तव्यापार देशरक्षणादिरङ्गेषु सर्वतोमुखाभिवृद्धिद्वारा श्रीरामराज्यस्य व्यवस्थापनार्थं भारतवर्षस्य अभिवृद्धौ निमग्नानां सर्वेषां सकुटुम्बानां आयुरारोग्यैश्वर्य सद्बुद्धि इत्यादि सर्वशुभफलप्राप्त्यर्थं सकलसत्कार्यसिद्ध्यर्थं च श्रीरामचन्द्ररूपान्तरस्य श्रीमद्वेङ्कटेश्वर परब्रह्मणः श्रीमदाञ्जनेयस्य च परिपूर्णानुग्रहसिद्ध्यर्थं श्रीमद्वाल्मीकिरामायणान्तर्गत सुन्दरकाण्डपारायणम् अन्योन्यसाहाय्येन आचार्यमुखेन करिष्यामहे। श्रीरामप्रार्थना। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री आञ्जनेय प्रार्थना। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम्। श्रीवाल्मीकि प्रार्थना। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्रीहनुमते नमः। अथ श्रीमद् रामायणे आदिकाव्ये बालकाण्डे संक्षेप
वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् परम् कौतूहलम् हि मे महर्षे त्वम् समर्थोऽसि ज्ञातुमेवम् विधम् नरम् श्रुत्वा चैतत्त्रिलोकज्ञः वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहम् बुद्ध्वा तैर्युक्तः श्रूयताम् नरः इक्ष्वाकुवंशप्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासः गूढजत्रुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिसमः श्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये
वीर्येण हिमवादिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नम् रामं सत्यपराक्रमम् ज्येष्ठम् श्रेष्ठगुणैर्युक्तम् प्रियम् दशरथः सुतम् प्रकृतीनाम् हितैर्युक्तम् प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकेयी पूर्वम् दत्तवरा देवी वरमेन मयाचत विवासनम् च रामस्य भरतस्याभिषेचनम् ससत्यवचनात्रा च धर्मपाशेन संयतः विवासयामास सुतम् रामम् दशरथः प्रियम् स जगामवनम् वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तम् व्रजन्तम् प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरन्दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यम् प्राणसमाहिता जनकस्य कुले जाता देवमायेन निर्मिता सर्वलक्षणसम्पन्नाः नारीणामुत्तमा वधूः सीताप्यनुगता रामम् शशिनम् रोहिणी यथा पौरैरनुगतो दूरम् पित्रा दशरथेन च शृङ्गिवेरपुरे सूतम् गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिम् प्रियम् गुहेन सहितो रामः लक्ष्मणेन च सीतया देवनेन वनम् गत्वा नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथम् कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशाः तत्र तेऽन्यवसन् सुखम् चित्रकूटम् गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गम् जगाम विलपन् सुतम् मृते तु तस्मिन् भरतः वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यम् महाबलः स जगामवनम् वीरः
रामपादप्रसादकः गत्वा तु स महात्मानम् रामम् सत्यपराक्रमम् अयाचद्भ्रातरम् रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञः इति रामम् वचोब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशात् राज्यम् रामो महाबलः पादुके चास्य राज्याय न्यासम् दत्त्वा पुनः पुनः निवर्तयामास ततः भरतम् भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यम् रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रः दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् रामो राजीवलोचनः विराधम् राक्षसम् हत्वा शरभङ्गम् ददर्शः सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरम् तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रम् शरासनम् खड्गम् च परमप्रीतः तूणीचाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुरराक्षसाम् स तेषाम् प्रतिशुश्राव राक्षसानाम् तथा वने प्रतिज्ञातश्च रामेण वधः संयतिरक्षसाम् ऋषीणामग्निकल्पानाम् दण्डकारण्यवासिनाम् तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् खरम् त्रिशिरसम् चैव दूषणम् चैव राक्षसम् निजघानरणे रामः तेषाम् चैव पदानुगान् वने तस्मिन्निवसता जनस्थाननिवासिनाम् रक्षसाम् निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवथम् श्रुत्वा रावणः क्रोधमूर्च्छितः सहायम् वरयामास मारीचम् नाम राक्षसम् वार्यमाणः सुबहुशः मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्यनुतत्वाक्यम् रावणः कालचोदितः
जगाम सह मारीचः तस्याश्रमपदम् तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्याम् रामस्य गृध्रम् हत्वा जटायुषम् गृध्रम् च निहतम् दृष्ट्वा हृदाम् श्रुत्वा च मैथिलीम् राघवः शोकसन्तप्तः विललापाकुलेन्द्रियः ततस्तेनैव शोकेन वृद्धम् दग्ध्वा जटायुषम् मार्गमाणो वने सीताम् राक्षसम् सन्ददर्शः कबन्धम् नाम रूपेण विकृतम् घोरदर्शनम् तन्निहत्य महाबाहुः ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीम् धर्मचारिणीम् श्रमणीम् धर्मनिपुणाम् अभिगच्छेति राघवम् सोऽभ्यगच्छन् महातेजाः शबरीम् शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वम् शंसद्रामो महाबलः आदितस्तद्यथावृत्तम् सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वम् श्रुत्वा रामस्य वानरः चकार सख्यम् रामेण प्रीतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रति रामायावेदितम् सर्वम् प्रणयात् दुःखितेन च प्रतिज्ञातम् च रामेण तदा वालिवधम् प्रति वालिनश्च बलम् तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यम् वीर्येण राघवे राघव प्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवः महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन जिक्षेप सम्पूर्णम् दशयोजनम् बिभेद च पुनः सालान् सप्तैकेन महेशुना गिरिम् रसातलम् चैव जनयन् प्रत्ययम् तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धाम् रामसहितः जगामजगुहाम् तदा ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गळः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदाताराम् सुग्रीवेण समागतः निजघान च तत्रैनम्
शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तत्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजाम् ततो गृद्धस्य वचनात् संवादेर्हनुमान् बली शतयोजनविस्तीर्णम् पुप्लुवेलवनार्णवम् तत्र लङ्काम् समासाद्य पुरीम् रावणपालिताम् दर्शसीताम् ध्यायन्तीम् अशोकवनिकाम् गताम् निवेदयित्वाभिज्ञानम् प्रवृत्तिम् च निवेद्य च समाश्वास्य च वैदेहीम् मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षम् च निष्पिष्य ग्रहणम् समुपागमत् अस्त्रेणोन्मुक्तमात्मानम् ज्ञात्वा पैतामहाद्वरात् मर्षयन् राक्षसान् वीरः यन्त्रिणस्तान् यदुच्छया ततो दग्ध्वा पुरीम् लङ्काम् ऋते सीताम् च मैथिलीम् रामाय प्रियमाख्यातुम् पुनरायान् महाकविः सोऽभियम्य महात्मानम् कृत्वा रामम् प्रदक्षिणम् न्यवेदयतमेयात्मा दृष्टा सीतेति तत्त्वतः ततः सुग्रीवसहितः गत्वा तीरम् महोदधेः समुद्रम् क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानम् समुद्रः सरिताम् पतिः समुद्रवचनाच्चैव नलम् सेतुमकारयत् तेन गत्वा पुरीम् लङ्काम् हत्वा रावणमाहवे रामः सीतामनुप्राप्य पराम् व्रीडामुपागमत् तामुवाच ततो रामः परुषम् जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनम् सदी ततोऽग्निवचनात् सीताम् ज्ञात्वा विगतकल्मषाम् बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यम् सचराचरम् सदेवर्षिगणम् तुष्टम् राघवस्य महात्मनः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रम् विभीषणम् कृतकृत्यस्तदा रामः विज्वरः प्रमुमोदः देवताभ्यो वरम् प्राप्य समुत्थाप्य च वानरान् अयोध्याम् प्रस्थितो रामः पुष्पकेण सुहृद्वृतः
भरद्वाजाश्रमम् गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकम् रामः हनूमन्तम् व्यसर्जयत् पुनराख्यायिकाम् जल्पन् सुग्रीवसहितस्तदा पुष्पकम् तत्समारुह्य नन्दिग्रामम् ययौ तदा नन्दिग्रामे जटान् हित्वा भ्रातुभिः सहितो नघः रामः सीतामनुप्राप्य राज्यम् पुनरवाप्तवान् प्रहृष्टो मुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयोऽरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणम् किञ्चित् रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यम् भविष्यन्ति पतिव्रताः न चान्निजम् भयम् किञ्चित् नाप्सु मज्जन्ति जन्तवः न वा तजम् भयम् किञ्चित् नापि ज्वरकृतम् तथा न चापि क्षुद्भयम् तत्र न तस्करभयम् तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यम् प्रमुदिताः सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवाम् कोट्ययुतम् दत्त्वा विद्वद्भ्यो विधिपूर्वकम् असङ्ख्येयम् धनम् दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशाच्छतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यम् च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति 10 वर्षसहस्राणि 10 वर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकम् प्रयास्यति इदम् पवित्रम् पापघ्नम् पुण्यम् वेदैश्च संहितम् यः पठेत् रामचरितम् सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यम् पठन् रामायणम् नरः स पुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वागृषभत्वमीयात् स्याक्षत्रियो भूमिपतित्वमीयात् वणिज्ञनः पुण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इति श्रीमद् रामायणे आदिकाव्ये बालकाण्डे संक्षेपरामायणम् अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः रामभद्रमहेश्वास रघुवीरनृपोत्तमा भोगशास्यान्तकास्माकम् रक्षाम् देहि
दृश्यते ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुम् चारणाचरिते पथि ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुम् चारणाचरिते पथि दुष्करम् निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्म वानरः समुदग्रशिरो ग्रीवः गवाम् पतिरिवा बभौ अथ वैढूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः स्वभावविहितैः चित्रैः धातुभिः समलङ्कृतम् कामरूपिभिराविष्टम् अधीक्ष्णम् समरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः सतस्य गिरिवर्यस्य तले नागवरायुधे तिष्ठन् कपिवरस्तत्र हृदेनाग इवा बभौ सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिम् कृत्वा चकार गमने मतिम् अञ्जलिम् प्राङ्मुखः कृत्वा पवनायात्मयोनये ततोऽभिववृधे गन्तुम् दक्षिणो दक्षिणाम् दिशम् प्लवङ्गप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधेराववृद्ध्यर्थम् समुद्र इव पर्वसु निष्प्रमाणः शरीरः सन् लिलङ्घयिषुरर्णवम् बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् सजजालतश्चापि मुहूर्तम् कपिपीडितः तरूणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशादयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृणः शैलः बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलम् सम्प्रसुस्राव मलम् मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीकैर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाः शैलः विशालाः समरः शिलाः मध्यमेनार्चिषा दुष्टः धूमराजीरिवानलः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विरुध्यानि
श्रुतैश्वरैः समहासत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीम् पूरयामास दिशश्चोपवनानि च शिरोभिः पृथुभिः सर्वाः व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकम् घोरम् ददम् शुद्धशनैः शिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्ज्वलुः पावकोद्दीप्ताः विविधुश्च सहस्रधा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषघ्राण्यपि नागानाम् न शेकुः शमितुम् विषम् भिद्यतेयम् गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ताविद्याधरास्तस्मात् उत्पेतुस्त्रीगणैः सह पारभूमिगतम् हित्वा हैममासवभाजनम् पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेख्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुडाः क्षीबाः रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनम् प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यधराः स्त्रियः विस्मिताः सस्मितास्तस्थुः आकाशे रमणैः सह दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः सहितास्तस्थुराकाशे वीक्षाम् चक्रुश्च पर्वतम् शुश्रुभुश्च तदा शब्दम् ऋषीणाम् भावितात्मनाम् चारणानाम् च सिद्धानाम् स्थितानाम् विमलेऽम्बरे एष पर्वतसङ्काशः हनूमान् मारुतात्मजः तितीर्षति महावेगः समुद्रम् मकरालयम् रामार्थम् वानरार्थम् च चिकीर्षन् कर्म दुष्करम् समुद्रस्य परम् पारम् दुष्प्रापम् प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषाम् महात्मनाम् तमप्रेयम् ददृशुः पर्वते वानरर्षभम् दुधुवे च सरोमाणि चकम्पे चाचलोपमः ननाद सुमहानादम् सुमहानिवतो यदः आनुपूर्व्येण वृत्तम् च लाङ्गूलम् लोमभिश्चितम् उत्पदिश्यन् विचिक्षेप पक्षिराज इवोरगम् तस्य लाङ्गूलमाविद्धम् आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव क्रियमाणो महोरगः
सन्निभौ ससाद च कपिः कट्याम् चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधराम् तेजः सत्त्वम् तथा वीर्यम् आविवेश सवीर्यवान् मार्गमालोकयन् दूरात् ऊर्ध्वम् प्रणीते क्षणः रुरोध हृदये प्राणान् आकाशमवलोकयन् अभ्याम् दृढमवस्थानम् कृत्वा स कपिकुञ्जरः निकुञ्च्य कर्णौ हनुमान् उत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ इदम् वचनमब्रवीत् यथा राघव निर्मुक्तः शरश्वसन विक्रमः गच्छेत्तद्वद्गमिष्यामि लङ्काम् रावणपालिताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायाम् जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीता न द्रक्ष्याम्यकृतश्रमः बद्ध्वा राक्षसराजानम् समानेष्यामि रावणम् सर्वथा कृतकार्योऽहम् एष्यामि सह सीतया समानेष्यामि वा लङ्काम् समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाथात वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः समुत्पतति तस्मिन्सु वेगात्तेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिपकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे ऊरुवेगोद्धता वृक्षाः मुहूर्तम् कपिमन्वयुः प्रस्थितम् दीर्घमध्वानम् स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मथिताः सालश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तम् सैन्या इव महीपतिम् सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारः बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षाः यमज्जन्लवणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये सनानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः कद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ता सुहृदो यथा
लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत् गृहाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ समहार्णवः पुष्पौघेणानुबद्धेन नानावर्णेन वानरः बभौ मेघ इवाकाशे विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैः स्तोयमदृश्यत ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ चापि सोर्मिजालं महार्णवम् पिपासुरिव चाकाशम् ददृशे स महाकविः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशेते पर्वतस्थाविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशेते चन्द्रसूर्यादिवोदितौ मुखं नासिकया तस्य ताम्रया ताम्रमाबभौ सन्ध्यया समभिस्पृष्टम् यथा तत्सूर्यमण्डलम् लाङ्गूलम् च समाविद्धम् प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशी भास्करः स्फिक्तेशेनातिताम्रेण रराजस महाकविः महदाधारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुः जीमूत इव गर्जति खेयथा निपतन्त्युल्काः ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशः व्यायतः शुशुभे कविः प्रवृद्ध इव मातङ्गः कक्ष्यया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टा नौर्यासीत् तदा कविः यं यं देशं समुद्रस्य जगाम स महाकविः ससतस्योरुवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानाम् उरसा शैलवर्ष्मणाम् अभिघ्नंस्तु महावेगः उप्लुवे स महाकविः कविवातश्च बलवान् मेघवातश्च निःसृतः सागरम् भीमनिर्घोषम् कम्पयामास दुर्भृशम् विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलः विकिरन्निव रोदसी मेरुबन्दरसङ्काशान् उद्धतान् स महार्णवे अधिक्रामन् महावेगः तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतम् जलम् स जलदम् तदा अम्बरस्थम् विबभ्राज शारदाभ्रविवाततम् तिमिरग्रजशाः कूर्माः दृश्यन्ते विवृतास्तदा
वस्त्रापकर्षणेनेव शरीराणि शरीरिणाम् प्लवमानम् समीक्ष्याथ भुजङ्गाः सागरालयः व्योम्नितम् कपिशार्दूलम् सुवर्ण इति वेदिरे 10 योजन विस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जले चारुतरा भवत् श्वेताभ्रगणराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया विगतालवणाम्भसि शुशुभे स महातेजाः महाकायो महाकविः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानाम् पक्षिराज इव व्रजन् हनूमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च कविराकृष्यमाणानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानम् नृतम् दृष्ट्वा प्लवङ्गम् तरितम् तदा ववर्षुः पुष्पवर्षाणि देवगन्धर्वदानवाः तथापरहितम् सूर्यः प्लवन्तम् वानरोत्तमम् सिषेवे च तथा वायुः रामकार्यार्थसिद्धये ऋषयस्तुष्टुमुश्चैनम् प्लवमानम् विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो महोजसम् नागाश्च तुष्टुवर्यक्षाः रक्षांसि विबुधार्थकाः प्रेक्ष्य सर्वे कपिवरम् सहसा विगतक्लमम् तस्मिन् प्लवकशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यम् वानरेन्द्रस्य यदि नाहम् हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायम् नावसीतुमर्हति तथा मया विधातव्यम् विश्वमेत यथा कपिः शेषम् च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिम् साध्वीम् समुद्रश्छन्दमम्भसि हिरण्यनाभम् मैनाकम् उवाच गिरिसत्तमम् त्वमिहासुरसङ्घानाम् पातालतलवासिनाम् देवराज्ञा गिरिश्रेष्ठ परिघः सन्निवेशितः त्वमेषाम् जातवीर्याणाम् पुनरेवोत्पदिष्यताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगोर्ध्वमदश्चैव शक्तिस्ते शैलवर्धितुम् तस्मात् सञ्चोदयामि त्वाम् उत्तिष्ठ गिरिसत्तमा स एष कपिशार्दूलः त्वामुपर्येति वीर्यवान् हनूमान् रामकार्यार्थम्
भीमकर्माखमाप्लुतः अस्य साह्यम् मया कार्यम् इक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवः पूज्याः परम् पूज्य गुरुसाचिव्यमस्माकम् ननः कार्यमतिक्रमेत् कर्तव्यमकृतम् कार्यम् सदा मन्युमुदीरयेत् सलिलालूर्ध्वमुत्तिष्ठ तिष्ठत्वेषकपिस्त्रयी अस्माकमतिथिश्चैव पूज्यश्च प्लवताम् वरः चामीकरमहानाभ देवगन्धर्वसेविता हनुमांस्त्वयि विश्रान्तः ततः शेषम् गमिष्यति काकुत्स्थस्यानृशंस्यम् च मैथिल्याश्च विवासनम् श्रमम् च प्लवकेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यनाभो मैनाकः निशम्य लवणाम्भसः उत्पपादजलाल्पूर्णम् महाद्रुमलतायुतः ससागरजलमभित्वा बभूवाभ्युत्थितस्तदा यथा जलधरम् भित्वा दीप्तरश्मिर्दिवाकरः समहात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भनिभैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः आलिकद्भिरिवाम्बरम् तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशम् शस्त्रसङ्काशम् अभवत्काञ्चनप्रभम् जातरूपमयैः शृङ्गैः भ्राजमानैः स्वयम् प्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः समुत्थितमसङ्गेन हनुमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः सतमुत्थितमत्यर्थम् महावेगो महाकविः उरसा पातयामास जीमूतमिव मारुतः सततापातितस्तेन कविना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् जहर्ष च ननन्द च तमाकाशगतम् वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यम् अब्रवीत् पर्वतः कपिम् मानुषम् धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करम् कृतवान् कर्म त्वमिदम् वानरोत्तमा निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखम् राघवस्य कुले जातैः उदधिः परिवर्धितः सत्त्वाम् रामहिते युक्तम् प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः सोऽयम् तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः तिष्ठ त्वम् कपिशार्दूल मयि विश्रम्य गम्यताम् योजनानाम् शतम् चापि कपिरेष समाप्लुतः तव सानुषु विश्रान्तः शेषम् प्रक्रमतामिति
स्वान्तोऽनुगमिष्यसि अस्माकमपि सम्बन्धः कविमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगामारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कविकुञ्जरा अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनस्तादृशो महान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कविकुञ्जर पूजिते त्वयि धर्मज्ञः पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् ते हि जग्मुर्दिशः सर्वाः गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षान् चिच्छेद वज्रेण तत्र तत्र सहस्रशः समाहुवागतः क्रुद्धः वज्रमुद्यम्य देवदात् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तमा गुप्तपक्षसमग्रश्च तव मित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कविमुख्यमहागुणः कस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमताः कर्तुम् त्वमर्हसि महाकवे श्रमं मोक्षय पूजां च गृहाण कपिसत्तमा प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कविश्रेष्ठः तन्नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यम् मन्युरेशोपनीयताम् त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरे इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्याम् बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः अथोर्ध्वम् दूरमुत्प्लत्य हित्वा शैलमहार्णवो पितुः पन्थानमास्थाय जरामविमलेऽम्बरे भूयश्चोर्ध्वगतिम् प्राप्य गिरिम् नमवलोकयन् वायुसूनुर्निरालम्बे जगामविमलेऽम्बरे तद्वितीयम् हनोमतः दृष्ट्वा कर्म सुदुष्करम् प्रशशंसुः सुराः सर्वे
सिद्धाश्च परमर्षयः देवताश्च भवन् हृष्टाः तत्रस्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षस्य वासवः उवाच वचनं धीमान् परितोषात् स गद्गदम् सुनाभम् पर्वतः श्रेष्ठम् स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयम् ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् साह्यम् कृतम् ते सुमहत् विक्रान्तस्य हनूमतः क्रमतो योजनशतम् निर्भयस्य भये सति रामस्यैष हि दूत्येन याति दाशरथे हरिः सत्क्रियाम् कुर्वता तस्य तोषितोऽस्मि दृढम् त्वया ततः प्रहर्षमगमत् विपुलम् पर्वतोत्तमः देवतानाम् पतिम् दृष्ट्वा परितुष्टम् शतक्रतुम् स वै दत्तवरशैलः बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशाम् सुरसाम् नागमातरम् अयम् वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान् नाम तस्य त्वम् मुहूर्तम् विघ्नमाचर राक्षसम् रूपमास्थाय सुघोरम् पर्वतोपमम् दंष्ट्राकराळम् पिङ्गाक्षम् वक्त्रम् कृत्वा नभस्समम् बलमिच्छामहे ज्ञातुम् भूयश्चास्य पराक्रमम् त्वाम् विदेश्यत्युपायेन विशालम् वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसम् वपुः विकृतम् च विरूपम् च सर्वस्य च भयावहम् प्लवमानम् हनूमन्तम् आवृत्येदमुवाचः मम भक्षः प्रतिष्ठस्त्वम् ईश्वरैर्वानरर्षभा अहम् त्वा भक्षयिष्यामि प्रविशेदम् ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रहृष्टवचनः श्रीमान् इदम् वचनमब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशम् दूतोऽहम् गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यम् विषयवासिनी अथवा मैथिलीम् दृष्ट्वा रामम् चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रम् सत्यम् प्रतिशृणोमि ते एवमुक्ता हनूमता सुरसा कामरूपिणी अब्रवीम्नादिवर्तेन कश्चिदेशवरो मम तम् प्रयान्तम् समुद्दीक्ष्य सुरसा
वाक्यमब्रवीत् बलम् जिज्ञासमाना वै नागमाता हनूमतः प्रविश्य वदनम् मेद्य गन्तव्यम् वानरोत्तमा वर एष पुरा दत्तः मम धात्रेति सत्वरा व्यादाय वक्त्रम् विपुलम् स्थिरा सा मारुतेः पुरः एवमुक्तः सुरसया रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रम् येन माम् विजयिष्यसे इत्युक्त्वा सुरसाम् क्रुद्धः दशयोजनमायतः दशयोजनविस्तारः बभूव हनुमांस्तथा तम् दृष्ट्वा मेघसङ्काशम् दशयोजनमायतम् चकार सुरसा चास्यम् 20 योजनमायतम् ताम् दृष्ट्वा विस्तृतास्याम् तु वायुपुत्रः सुबुद्धिमान् हनूमांस्तु ततः क्रुद्धः 30 योजनमायतः चकार सुरसा वक्त्रम् 40 तथोच्छ्रितम् बभूव हनुमान् वीरः 50 योजनोच्छ्रितः चकार सुरसा वक्त्रम् 60 योजनमायतम् तथैव हनुमान् वीरः 70 योजनोच्छ्रितः चकार सुरसा वक्त्रम् 80 योजनायतम् हनुमानजलप्रख्यः 90 योजनोच्छ्रितः चकार सुरसा वक्त्रम् 100 योजनमायतम् तद्दृष्ट्वा व्याधितम् त्वास्यम् वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वम् सुरसया सुघोरम् नरकोपमम् सुसंक्षिप्यात्मनः कायम् बभूवाङ्गुष्ठमात्रकः सोऽधिपत्याशु तद्वक्त्रम् निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान् इदम् वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रम् दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीत् वरस्तव तम् दृष्ट्वा वदनान्मुक्तम् चन्द्रम् राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् समानयस्व वैदेही राघवेण महात्मना तत्तृतीयम् हनूमतः दृष्ट्वा कर्मसु दुष्करम् साधु साध्विति भूतानि प्रशशंसस्तदा हरिम् ससागरमनादृश्यम् अभ्येत्य वरुणालयम् जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पदकैश्च निषेविते चरिते कैशिकाचार्यैः ऐरावत निषेविते सिंहकुञ्जरशार्दूलपटघोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनि समाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते वहता हव्यमत्यर्थम् सेवते चित्रभानुना
ग्रह नक्षत्र चंद्रार्कतारा विभूषिते महर्षि गण गंधर्व नाग यक्ष समाकुले विमुक्ते विमले विश्वे विश्वावसु निषेविते देवराज गजाक्रान्ते चंद्र सूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्म निर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वरैः जगामवायुमार्गे तु गरुत्मानिव मारुतिः प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेम्बरं निरालम्बम् लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वम् चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायाम् चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगोध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श समहत्सत्त्वम् उत्थितम् लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननम् कपिराजेन कथितम् सत्त्वम् अद्भुतदर्शनम् छायाग्राहि महावीर्यम् तदिदम् नात्र संशयः सताम् बुद्ध्यार्थतत्त्वेन सिंहिकाम् मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानम् महाकपेः वक्त्रम् प्रसारयामास पाताळान्तरसन्निभम् घनराजीव गर्जन्ति वानरम् समभिद्रवत् सददर्श ततस्तस्य विवृतम् सुमहन्मुखम् कायमात्रम् च मेधावी मर्माणि च महाकविः सतस्याविवृते वक्त्रे वज्रसंहासनः कविः संक्षिप्य मूलात्मानम् निष्पपात महाबलः आस्ये तस्यादिमज्जन्तम् ददृशः सिद्धचारणाः ग्रस्यमानम् यथा चन्द्रम् पूर्णम् पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः ताम् तु दृष्ट्वा च धृत्या च दाक्षिण्येन निपात्य च सकभिप्रवरो वेगात् ववृधे पुनरात्मवान् हृदहर्षाहनुमता पपात विधुराम्भसि ताम् हताम् वानरेणाशु पतिताम् वीक्ष्य सिंहिकाम् भूतान्याकाशचारिणी तमोचुः प्लवगोत्तमम् भीममध्यकृतम् कर्म महत्सत्त्वम् त्वया हतम्
साधयार्थमभिप्रेतम् अरिष्टम् प्लवताम्बर यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिदृष्टिर्मतिर्दाक्ष्यम् स्वकर्मसु न सीदति सतैः सम्भावितः पूज्यः प्रतिपन्नः प्रयोजनः जगामाकाशमाविश्य पन्नगाशनमत्कविः प्राप्तभूयिष्ठपालस्तु सर्वतः प्रतिलोकयन् योजनानाशरस्यान्ते वनराजिम् ददर्श च पतन्नेव विविधद्रुमभूषितम् द्वीपम् शाखामृगश्रेष्ठः मलयोपवनानि च सागरम् सागरानूपम् सागरानूपजान्द्रुमान् सागरस्य च पत्नीनाम् मुखान्यपि विलोकयन् समहामेघसङ्काशम् समीक्ष्यात्मानमात्मवान् निरुद्धन्तमिवाकाशम् चकारमतिमात्मतिम् कार्यवृद्धिम् प्रवेगम् च मम दृष्ट्वैव राक्षसाः मयि कौतूहलम् कुर्युः इति मेने महाकविः ततः शरीरम् संक्षिप्य तन्महीधरसन्निभम् पुनः प्रकृतिमापेदे वीतमोहरिवात्मवान् तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रिक्रमाणि विक्रम्य बलिवीर्यहरो हरिः स चारु नानाविधरूपधारी परम् समासाद्य समुद्रतीरम् परैरशक्यः प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनालिकेरे महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लङ्काम् गिरिवर्यमूर्ध्नि कविस्तु तस्मिन् निपपात पर्वते विधूय रूपम् यथयन् मृगद्विजान् ससागरम् दानवपन्नगायुतम् बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधे सतता ददर्श लङ्काममरावतीमिव इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः ससागरमनादृश्यम् अधिक्रम्य महाबलः त्रिकूटशिखरे लङ्काम् स्थिताम् स्वस्थो ददर्शः ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्थितस्तत्र बभौ पुष्पमयो यथा योजनानाम् शतम् श्रीमान् स्थित्वाप्युत्तमविक्रमः
अनिश्वसन् कपिस्तत्र नग्रानिमधिगच्छति शतान्यहं योजनानाम् क्रमेयं सुबहून्यपि किं पुनः सागरस्यान्तम् सङ्ख्यातं शतयोजनम् स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः जगाम वेगवान् लङ्काम् लङ्घयित्वा महोदधिम् शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगामनगवन्ति च शैलांश्च तरुसङ्ख्यन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च सदगाग्रे च तां लङ्काम् ददर्श पवनात्मजः सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियामुचुलिनाश्च कुटजाङ्गेतकानपि प्रियङ्गोन् गन्धपूर्णांश्च नीपान् सप्तशतांस्तदा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबन्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारुण्डवाकीर्णाः वापीः पद्मोत्पलायुताः आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैः सर्वर्तुफलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः समासाद्य च लक्ष्मीवान् लङ्काम् रावणपालिताम् परिकाभिः सपद्माभिः सोत्पलाभिरलङ्कृताम् सीतापहरणात् तेन रावणेन सुरक्षिताम् समन्ताद्विचरद्भिश्च राक्षसैरुग्रधन्विभिः काञ्चनेनावृताम् रम्याम् प्राकारेण महापुरीम् गृहैश्च ग्रहसङ्काशैः शारदाम्बुदसन्निभैः पाण्डराभिप्रतोळीभिः उच्चाभिरभिसंवृताम् अट्टालकशताकीर्णाम् पताकाध्वजमालिनीम् तोरणैः काञ्चनैर्दिव्यैः लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्काम् दिवि देवपुरीमिव गिरिमूर्ध्निस्थिताम् लङ्काम् पाण्डुरैर्भवनैः शुभैः ददर्श स कविश्रेष्ठः पुरमाकाशकम् यथा पालिताम् राक्षसेन्द्रेण निर्मिताम् विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् पुरीम् स्वप्रप्राकारजगनाम् विपुलाम्बुनवाम्बराम् शतघ्नीशूलकेशान्ताम् अट्टालकमतंसकाम् मनसेव कृताम् लङ्काम्
निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासशिखरप्रख्याम् आलिकन्तीमिवाम्बरम् दीयमानामिवाकाशम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराध्युषितां पुरा दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिसपाणिभिः रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयः भविष्यन्ति निरर्थकाः न हि युद्धेन वैरङ्गा शक्या जेतुं सुरैरपि इमां तु विषमां दुर्गां लङ्कां रावणपालिताम् प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेव हि गतिः वानराणां महात्मनाम् वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजाम् ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ताः क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्याः बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महते तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनूमांश्चिन्तयामास विनिश्चित्य मुहुर्मुहुः केनोपायेन पश्येयम् मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यम् रामस्य विदितात्मनः एकामेकश्च पश्येयम् रहिते जनकात्मजाम् भूताश्चार्था विपद्यन्ते देशकालविरोधिताः विप्लवन्दूतमासाद्य तमः सूर्योदये यथा
अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पंडितमानिनः न विनश्येत् कथं कार्यम् वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद्यर्थविदं कार्यम् रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम न ह्यस्य विदितं किञ्चित् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामधिपतिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदाम् विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति संचिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आजकाङ्क्षे तदा वीरः वैदेह्यादर्शनोत्सुकः सूर्ये चास्तङ्गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् तूर्णमुत्सृज्य वीर्यवान् प्रविवेश पुरीं रम्याम् सुविभक्तमहापथाम् प्रासादमालावितताम् सम्भैः काञ्चनराजतैः शातकुम्भमणिर्जालैः गन्धर्वनगरोपमाम् सप्तभूमाष्टभूमैश्च सददर्श महापुरीम् करैः स्फटिकसङ्कीर्णैः कार्तस्वरविभूषणैः वैडूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तदैः शुशुभिरेतानि भवनान्यत्र राक्षसाम् काञ्चनानि विचित्राणि तोरणानि च रक्षसाम् लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकाराम् दृष्ट्वा लङ्काम् महाकविः आसीद्विषण्णो हृष्टश्च वैदेह्यादर्शनोत्सुकः स पाण्डुरोद्विद्धविमानमालिनीम् महार्भजाम्बूनदजालतोरणाम् यशस्विनीम् रावणबाहुपालिताम् शपाचरैर्भीमफलैः समावृताम् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन विदध्य लोकम् उत्तिष्ठतेनैव सहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णम्
गच्छमानम् व्यवभासमानम् दर्शचन्द्रम् स हरिप्रवीरः प्रोक्तूयमानम् सरसीमहंसम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः। सलम्बशिखरे लम्बे लम्बतो यलसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः निशिलङ्काम् महासत्त्वः विवेश कपिकुञ्जरः रम्यकाननतो याढ्याम् पुरीम् रावणपालिताम् शारदाम्बुधरप्रख्यैः भवनैरुपशोभिताम् सागरोपमनिर्घोषाम् सागरानिलसेविताम् सुपुष्टबलसङ्घुष्टाम् यथैव विटपावतीम् चारुतोरणनिर्यूहाम् पाण्डुरद्वारतोरणाम् भुजगाचरिताम् गुप्ताम् शुभाम् भोगवतीमिव ताम् सविद्युद्घनाकीर्णाम् ज्योतिर्मार्गनिषेविताम् मन्दमारुतसञ्चाराम् यथेन्द्रस्यामरावतीम् शातकुम्भेन महता प्राकारेणाभिसंवृताम् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिषेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैः वैडूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतामलपाण्डुरैः वैडूर्यकृतसोपानैः स्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्घुष्टैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् वस्वौकसारा प्रतिमाम् ताम् वीक्ष्य नगरीम् ततः खमिवोत्पतितुम् कामाम् जहर्ष हनुमान् कपिः ताम् समीक्ष्य पुरीम् रम्याम् राक्षसाधिपतेः शुभाम् अनुत्तमामृद्धियुताम् चिन्तयामास वीर्यवान् ज्ञेयमन्येन नगरी शक्या धर्षयितुम् बलात् रक्षिता रावणबलैः उद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयम् भवेद्भूमिः मैन्दद्विविधयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य केतुमालस्य मम चैव गतिर्भवेत् समीक्ष्यतु महाबाहुः राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रान्तम् अभवत्प्रीतिमान् कपिः ताम् रत्नवसनोपेताम् कोष्ठागारावतंसकाम् यन्त्रागारस्तनीम् वृद्धाम्
प्रमदामिव भूषिताम् ताम् नष्टतिमिरान् दीप्तैः भास्वरैश्च महागृहैः नगरीम् राक्षसेन्द्रस्य ददर्श स महाकपिः अथ सा हरिशार्दूलम् प्रविशन्तम् महाबलम् नगरी स्वेन रूपेण ददर्श पवनात्मजम् सादम् हरिवरम् दृष्ट्वा लङ्का रावणबाधिता स्वयमेवोत्थिता तत्र विकृता ननदर्शना पुरस्तात् कविवर्यस्य वायुसूनोरतिष्ठता मुञ्चमाना महानादम् अब्रवीत् पवनात्मजम् कस्त्वम् केन च कार्येण इह प्राप्तो वनालय कथयस्वेह यत्तत्त्वम् यावत् प्राणाधरन्ति ते न शक्यम् खल्वियम् लङ्का प्रवेष्टुम् वानरत्वया रक्षिता रावणबलैः अभिगुप्ता समन्ततः अथ तामब्रवीद्वीरः हनूमानग्रहस्थिताम् कथयिष्यामि ते तत्त्वम् यन्माम् त्वम् परिपृच्छसि का त्वम् विरूपनयना पुरद्वारेव तिष्ठसि किमर्थम् चापि माम् रुद्ध्वा निर्भत्सयसि दारुणा हनूमद्वचनम् श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनम् क्रुद्धा परुषम् पवनात्मजम् अहम् राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धर्ष रक्षामि नगरीमिमाम् न शक्या मामवज्ञाय प्रवेष्टुम् नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अहम् हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि एतत्ते कथितम् मया लङ्काया वचनम् श्रुत्वा हनूमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः सताम् स्त्रीरूपविकृताम् दृष्ट्वा वानरपुङ्गवः आपभाषेत मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीम् लङ्काम् साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परम् कौतूहलम् हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनम् हि मे तस्य तद्वचनम् श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालिता न शक्यमद्यते द्रष्टुम् पुरीयम् वानराधमा ततः स कपिशार्दूलः तामुवाच निशाचरीम् दृष्ट्वा पुरीमिमाम् भद्रे पुनर्यास्ये यथा गतम् ततः कृत्वा महानादम् सा वै लङ्का भयावहम् तलेन वानरश्रेष्ठम् ताडयामास वेगिता ततः स कपिशार्दूलः लङ्कया ताडितो भृशम्
ननादसु महानादम् वीर्यवान् पवनात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैनाम् हनूमान् क्रोधमूर्च्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् प्राज्ञः ताम् दृष्ट्वा विनिपातिताम् कृपाञ्चकार तेजस्वी मन्यमानस्त्रियन्तु ताम् ततो वै भृशसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाचागर्वितम् वाक्यम् हनूमन्तम् प्लवङ्गमम् प्रसीद सुमहाबाहो त्रायस्व हरिसत्तमा समये सौम्यतिष्ठन्ति सत्त्ववन्तो महाबलाः अहम् तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहम् त्वया वीर विक्रमेण महाबला इदम् तु तथ्यम् शृणुवै ब्रुवन्त्या मे हरीश्वर स्वयम्भुवा पुरा दत्तम् वरदानं यथा मम यदा त्वां वानरः कश्चित् विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयम् रक्षसां भयमागतम् स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयं भूविहितः सत्यः न तस्यास्ति व्यतिक्रमः सीतानिमित्तम् राज्ञस्तु रावणस्य दुरात्मनः रक्षसाम् चैव सर्वेषाम् विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीम् रावणपालिताम् विधत्स्व सर्वकार्याणि यानि यानि हवाञ्छसि प्रविश्य शापोपहताम् हरीश्वर शुभाम् पुरीम् राक्षसमुख्यपालिताम् यदृच्छया त्वम् जनकात्मजाम् सतीम् विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः।